शान्तिरे स्वशान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो न अभयङ्कर सन्नः कर्मराजाभ्य भयन्नः पाशभ्यः दुदान्तिर्भोद ॐ सिद्धस्मिन्महागणाधिपतये नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः हते पुरन्दराभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्रह्मणेभ्यो नमः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ सुमुखश्चैकदन्तश्च कपिलोचकर्णकः लम्बोदरश्च विकटोऽनाथो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशहिताय नामानि अहपडे दृढयादवे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तु न जायते सुकलाम्बर